स्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गदगवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तरासमं नवमं बालचन्द्रं च दशमं तु विनायकः एकादश गणपतिं द्वादशेन्द्रो गजाननं द्वादशैतानि नामानि त्रिसन्ध्य यः पतिर्नरः न च विघ्नफलं तस्य सर्वसिद्धिकरः